इयम् आकाशवाणी। संप्रति वार्ताः श्रूयन्ताम्। प्रवाचिका साधना शर्मा। प्रथमं मुख्याः वार्ताः। भारतस्य अग्रिम राष्ट्रपतेः निर्वाचनाय भारतीय निर्वाचन आयोगेन कार्यसरणी घोषिता। षोडशस्य राष्ट्रपतेः निर्वाचनं जुलाई मासस्य षोडश दिनांके, मतगणना च एकविंशतितमे दिनांके भविष्यति। प्रधानमंत्री नरेन्द्र मोदी अद्य नवदिल्ल्यां बायोटेक स्टार्ट अप एक्सपो 2020 इत्यस्य उद्घाटनं कुर्वन् उक्तवान् यत् भारतं जैव दश देशानां पारिस्थितिकी तन्त्रांशे शीर्ष दश देशानां समूहं सम्प्रापणात् दूरं नास्ति। प्रधानमन्त्रिणा प्रोक्तं यत् ईरान भारताभ्यां देशाभ्यां कोविड रोगस्य पश्चात् समये परस्परः सहयोगः वर्धापितव्यः। रक्षामंत्री राजनाथ सिंहः वियतनामस्थस्य हाईपुंग नगरस्य होंग हा इति समुद्रस्थानके द्वादश द्रुतगानि जलवाहनानि प्रत्यर्पितवान्। अपि च क्रीडायां क्रिकेट क्रीडायाः 20-20 इत्यस्य संस्करणस्य पञ्च क्रीडात्मक श्रृंखलायां भारत दक्षिण अफ्रीका इति दले अद्य आरभ्य क्रीडिष्यतः। प्रियाः श्रोतारः, देशे कोविड महामारी संकटं इदानीम् अपि पूर्णतो न दूरीभूतम्। भवन्तः प्रार्थ्यन्ते यत् कोविड सूची औषधम् अवश्यमेव स्वीकुर्वन्तु, अनवधानतां नैव आचरन्तु, सहैव सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकुर्वन्तु, मुखनासिकावरकं धारयन्तु, सामाजिक दूरतां पालयन्तु, हस्तौ पादौ च यथासमयं प्रक्षालयन्तु। सावधानता अपि। इदानीं वार्ताः विस्तरेण। नवदिल्ल्याम् अद्य भारतस्य अग्रिम राष्ट्रपतेः निर्वाचनाय भारतीय निर्वाचन आयोगेन कार्यसरणिः घोषिता। अग्रिमः राष्ट्रपतिः षोडशः भविष्यति। मुख्य निर्वाचनायुक्तः राजीव कुमारः उक्तवान् यत् निर्वाचनं जुलाई मासस्य षोडश दिनांके भविष्यति। विषयेऽस्मिन् राजपत्रं जून मासस्य 15 दिनांके भविष्यति। प्रत्याशित्वेन पञ्जीकरणस्य अन्तिमा तिथिः अस्य क्रिस्तीय मासस्य 31 दिनांके भविष्यति। अस्यैव मासस्य 30 दिनांके नामांकनस्य प्रत्यावर्तनं सम्भविष्यति। मतगणना जुलाई मासस्य 21 दिनांके भविष्यति। जुलाई मासस्य 24 दिनांके श्रीरामनाथ कोविन्दस्य कार्यकालः समाप्तिं यास्यति। श्रीकुमारः उक्तवान् यत् निर्वाचनं गुप्त मतपत्र द्वारा भविष्यति, निष्पक्षं पारदर्शितायुतं च निर्वाचनं भवेत् इत्यस्य व्यवस्था सुनिश्चितं भविष्यति। प्रधानमन्त्रिणा श्रीनरेन्द्रमोदिना उक्तं यत् भारतस्य जैव अर्थव्यवस्था गत अष्टवर्षेष् अष्टगुणिता अभवत्। एषा 10 अर्बुद डॉलरतः वर्धित्वा 80 अर्बुद डॉलर राशि अभवत्। अद्य नवदिल्ल्याः प्रगति मैदान इत्यत्र आयोजितस्य बायोटेक स्टार्ट अप एक्सपो 2020 इत्यस्य उद्घाटनं कुर्वन् श्रीमोदी उक्तवान् यत् भारतं जैव प्रविधेः वैश्विक परिस्थितिकीं तन्त्रे शीर्ष दश देशानां समूहे सम्प्रापणात् दूरं नास्ति। तेन प्रोक्तं यत् गतेषु केषुचित् वर्षेष् भारतीयाः चिकित्सकाः वैज्ञानिकाश्च अशेषं विश्वं प्रतिभातः पराजितवन्तः। प्रधानमन्त्रिणा प्रोक्तं यत् जनसंख्यायां विविधता, जलवायु प्रतिभावतां, जनसंसाधनानां, व्यापारे सुगमतायाः, जैव उत्पादानां वर्धमाना याचना, भारतस्य जैव प्रविधेः क्षेत्रस्य सफलता च देशस्य शक्तिं बहुगुणं सबलं च अकरोत्। प्रधानमन्त्रिणा प्रोक्तं यत् विज्ञानम् एव प्रविधि अधुना विभिन्नेषु क्षेत्रेषु विकासस्य केन्द्रबिन्दु अस्ति। द्विदिवसं यावत् प्रचलितस्य बायोटेक स्टार्ट अप एक्सपो 2020 आयोजनं जैव प्रौद्योगिकी उद्योग अनुसन्धान सहायता परिषद स्थापना 10 वर्षं पूरयितुम् उपलक्ष्य कृता आसीत्। प्रधानमन्त्रिणा प्रोक्तं भारतं शिलातैल 10
प्रतिशतस्य एथेनॉल इत्यस्य मिश्रणस्य लक्ष्यं प्राप्तवत्। प्रधानमन्त्री श्रीनरेन्द्र मोदी ईरानस्य विदेश मन्त्रिणः हुसैन अमीर अब्दुल्ला हियानस्य स्वागतं कुर्वन् उभयोः देशयोः मध्ये दीर्घकालात् प्रचलन्तं सांस्कृतिकं सभ्यतागतं च सम्पर्कं स्मृतवान्। श्रीमोदी भारतस्य यात्रायाम् आगच्छता ईरानस्य विदेशमन्त्रिणा ह्यः इमां वार्तां कृतवान्। उभौ नेतारौ द्विपक्षीयस्य सहयोगस्य वर्धापने विस्तृतां चर्चां कृतवन्तौ। प्रधानमन्त्रिणा प्रोक्तं यत् उभाभ्यां देशाभ्यां कोविड रोगस्य पश्चात् समये परस्परः सहयोगः वर्धापितव्यः। अस्मात् पूर्वं विदेशमन्त्री डॉ एस जयशंकरः ईरानस्य विदेशमन्त्रिणा सह नवदिल्ल्यां विभिन्नेषु विषयेषु व्यापिकां चर्चाम् अकरोत्। संस्कृतवार्तायाः इदं संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अथवा न्यूज ऑन एआईआर चलदूरभाषीयतन्त्रांशे अपि उपलब्धो भविष्यति। रक्षामन्त्री राजनाथ सिंहः वियतनामस्थस्य हाइपुंग नगरस्य होंग हा इति समुद्रस्थानके द्वादश द्रुतगानि जलवाहनानि प्रत्यर्पितवान्। सः एकेन ट्वीट सन्देश माध्यमेन उक्तवान् यत् महतः आनन्दस्य अवसरः अस्ति अयम् यत् प्रयोजनायाः सफलता पूर्त्यवसरे ऐतिहासिके अस्मिन् समारोहे प्रतिभागित्वं क्रियते। सः उक्तवान् यत् भारत निर्मितम् विश्वस्मै निर्मितम् इति अभियानस्य इदं देदीप्यमानम् उदाहरणम् अस्ति। तेन अग्रे योजितं यत् अयं महतः हर्षस्य विषयः अस्ति यदि वियतनाम सदृशानि मित्राणि सैन्य उद्योग विवर्धने अस्मत् सहगामिनि भविष्यन्तीति चेत्। कोविड रोगतः स्वस्थतामितिः साम्प्रतं सम्पूर्णेऽपि देशे 98.71% अस्ति। राष्ट्रव्यापिनः सूच्यौषध प्रदानाभियानान्तर्गतं च प्रायशः 94.5 कोटि अधिकेभ्यः जनेभ्यः सूची औषधानि सन्ति प्रदत्तानि, यत्र विगतासु 24 होरासु 3,500 संख्याकाः जनाः स्वस्थीभूताः। तत्रैव सपाद 7,000 संख्याकाः प्रायः जनाः नवीन प्रकरणत्वेन पञ्जीकृताः सन्ति। अस्मिन्नेव कालावधौ प्रायशः 15,00,000 संख्याकेभ्यः जनेभ्यः सूची औषधं प्रदत्तमस्ति इति स्वास्थ्य मन्त्रालयेन सूचितम्। राष्ट्रम् अद्य महते स्वतन्त्रता सेनान्यै भगवते बिरसा मुण्डा महोदयाय तस्य पुण्यतिथौ श्रद्धाञ्जलिम् अर्पयति। श्री मुण्डा जनजातीयानां महान् नेता अपि च लोकनायकः आसीत्। स्वाधीनतायाः आन्दोलने मुण्डायाः योगदानं स्मरन् गृहमन्त्री अमितशाहः ट्वीट सन्देशे प्रोक्तवान् यत् बिरसा मुण्डायाः स्वतन्त्रता संग्रामे महत्वपूर्णा भूमिका आसीत्। क्रिकेट क्रीडायाः 20:20 इति संस्करणस्य पञ्च क्रीडात्मक श्रृंखलायां भारत दक्षिण अफ्रीका इति दले अद्य आरभ्य क्रीडिष्यतः। प्रथमा क्रीडा नवदिल्ल्यां 7:00 अरुण जेटली क्रीडांगणे अद्यैव भविष्यति। भारतीय दलस्य नेतृत्वं ऋषभ पन्तः करिष्यति यतोहि दलनायकः केएल राहुलः कूर्पर प्रणीतत्वात् विश्रामं नयति। दक्षिण अफ्रीकायाः दलस्य च नेतृत्वं तेम्बा बावुमा इति क्रीडकः करिष्यति। क्रमशः उभे दले द्वादश तालिकायां कटके 14 दिनांके विशाखापत्तनम् इत्यत्र 17 दिनांके राजकोटे इत्यत्र अपि च अस्यैव मासस्य 19 दिनांके श्रृंखलायाः अन्तिमा क्रीडा बेंगलुरुनगरे क्रीडिष्यति। इति वार्ताः।